चंदन लागल है तऽ भऽ गेलै। राति वाला अभी तक आँखि पर सुतल ना। ओकरे नहि लागल। हम कतऽ हम सुने नहि छी जे कतऽ छी। चलि दिन एगो लागल है करो। आइए कोई घंटी डोलावे वाला रहे तब न चल। छोटका बेटा मुँह देखते रह गए। साधारण नमः। इदं धूपं आघ्रापयामि अपां वरुणादि शांति कलशाधिष्ठित गणेशादि देवताभ्यो न फूल चानन अक्षत इदं दीपं दर्शयामि। ओहि जना अगरबत्ती देखाबऽ में। इदं दीपं दर्शयामि अपां शांति कलशाधिष्ठित गणेशादि देवताभ्यो नमः। आधा पर कऽ के बतबै प्रसाद में दोना में धरे न। शर्करा खंड खाद्यानि दधिक्षीर दोना में धरे दियौ आधा कऽ के। भोज्यं नैवेद्यं प्रतिगृह्यताम्। इदं नैवेद्यं निवेदयामि अपां पतिवरुणादि शांति कलशाधिष्ठित गणेशादि देवताभ्यो नमः। जल लग प्रसाद समर्पयामि। फेर जल इदम आचमनीयं जलं समर्पयामि। श्री अपां पति वरुणादि शांति कलशाधिष्ठित गणेशादि देवताभ्यो नमः। ओम सुपास हस्ताय हखासनाय जलाधिनाथाय नमो नमस्ते। मंत्र पुष्पांजलि अपांपति वरुणादि शांति कलशाधिष्ठित गणेशादि आवाहित देवताः। नहीं और ओम गणपति नमः। गणपति नमः। गणपतिम् आवाहयामि स्थापयामि। ओम गौर्यै नमः। गौरी आवाहयामि स्थापयामि। पद्मायै नमः। पद्मा आवाहयामि स्थापयामि। सती आवाहयामि स्थापयामि। मेधा आवाहयामि स्थापयामि। सावित्री आवाहयामि स्थापयामि। विजया आवाहयामि स्थापयामि। जया आवाहयामि स्थापयामि। देवसेना आवाहयामि स्थापयामि। स्वधा आवाहयामि स्थापयामि। स्वाहा आवाहयामि स्थापयामि। मातृ आवाहयामि स्थापयामि। लोकमातृ आवाहयामि स्थापयामि। धृति आवाहयामि स्थापयामि। पुष्टि आवाहयामि स्थापयामि। तुष्टि आवाहयामि स्थापयामि। दुनू गोटे के कुल देवता अलग है, कुल देवता के नाम लगा। आत्मनः कुल देवता आवाहयामि स्थापयामि। ओम आयु आयु आरोग्य ऐश्वर्यम ददध्वं मातरो मम निर्विघ्नं सर्वकार्येषु कुरुध्वं स गणाधिपाः। मंत्र पुष्पांजलि गणपति दुर्गा श्री सहिता गौरियादि षोडश मातृका यो नमः। एतानि पाद्य अर्घात्मनि स्नानीय गणपति दुर्गा श्री सहिता गौरियादि षोडश मातृकाभ्यो नमः। पंचामृत पंचामृतम मया नीतं पयोदधि घृतं मधु शर्करा च समायुक्तम स्नानार्थं प्रतिगृह्यताम्। इदं पंचामृत स्नानीयं गणपति दुर्गा श्री सहिता गौर्यादि षोडश मातृकाभ्यो नमः। जल इदं शुद्धोदक स्नानीयं गणपति दुर्गा श्री सहिता गौर्यादि षोडश मातृकाभ्यो नमः। गणपति दुर्गा श्री सहिता गौर्यादि षोडश मातृकाभ्यो नमः। शुद्ध जल पीला चंदन इदं केसरी चंदन इदं केसरी चंदनम गणपति दुर्गा श्री सहिता गौर्यादि षोडश मातृकाभ्यो नमः। इदं रक्त चंदनम गणपति दुर्गा श्री सहिता गौर्यादि षोडश मातृकाभ्यो नमः। यहाँ पंडित जी को अच्छा गणपति दुर्गा श्री सहिता गौर्यादि षोडश मातृकाभ्यो नमः। पुष्प धृति पुष्टि तथा तुष्टि आत्मनः कुलदेवता। दुइब the दियौन। इदं दुर्वादलम गणपति दुर्गा श्री सहिता। गौरी आदि षोडश मातृका भ्यो नमः। बेलपत्र दऽ दियौन। इदं बिल्वपत्रम गणपति दुर्गा श्री सहिता गौरी आदि षोडश मातृका भ्यो नमः। इदम अबीराभरणम गणपति दुर्गा श्री सहिता गौरी आदि षोडश मातृका भ्यो नमः। यानी सिंदूर दऽ दियौन, सिंदूर भैया के फूल पे लगा कऽ सिंदूराभरणम गणपति दुर्गा गौरी आदि षोडश मातृका भ्यो नमः। इदं धूपम आघ्रापयामि गणपति दुर्गा श्री सहिता गौरी आदि षोडश मातृका भ्यो नमः। फूल चंदन अक्षत लगा दीप लगा। इदं दीपम दर्शयामि। इदं दीपम दर्शयामि गणपति दुर्गा श्री सहिता गौरी आदि षोडश मातृका भ्यो नमः। हाथ पर जल लगा कर नीचा में खसा लिया, प्रसाद में हाथ लगा ओइसे नीचा भौम इहागत या ओइसे नीचा भौम इहागत या किसान कौन है बुद्ध इहागत या वो तो क्या नहीं आ जाता है। चलो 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 आ गया तो बृहस्पति यहाँ गच्छ यह सीधा सामने, शुक्र यहाँ गच्छ यह सीधा सामने बीच में, शनैश्चर यहाँ गच्छ यह सीधा सामने बीच में। केजरीवाल के फोन करो ना, अरे गेलै दक्षिण बढ़िया। हाँ, राहु यहाँ गच्छ यह सब तो केतु यहाँ गच्छ यह श्री सूर्य आदि नवग्रह यहाँ गच्छ यह 5 स्टार में चल चल लगा। ये कहानी पाद्य स्नानी सूर्य आदि केजरीवाल की हिट में थोड़ा तो बोलते हो नहीं, पर कहलिए मंदिर बेलपत्र।